Shrimad Bhagavad Gita. ॐ श्री परमात्मने नमः। अष्टादशोऽध्याय, मोक्षयोग। अर्जुन उवाच, सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्, त्यागस्य च हृषीकेश पृथक् केशी निषूदन। ब्रह्माग्नौ ब्राह्मणाहुतं, ब्रह्म एव न गन्तव्यं, ब्रह्म कर्म समाधिना। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। श्री भगवान् उवाच, काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः, सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणाः। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। त्याज्यं दोषमविद्येके कर्म प्राहुर्मनीषिणः, यज्ञदान तपः कर्म न त्याज्यमिति चापरे। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम, त्यागो हि पुरुषो व्याघ्र त्रिविधः सम्प्रकीर्तितः। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत्, यज्ञदानं तपश्चैव पावनानि मनीषिणाम्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। एतानि अपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते, मोहात्तस्य परित्यागः तामसः परिकीर्तितः। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। दुःखम् इति एव यत् कर्म कायक्लेश भयात् त्यजेत्, स कृत्वा राजसं त्यागं नैव त्यागं फलं लभेत्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। कार्यम् इति एव यत् कर्म नियतं क्रियते अर्जुन, सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्त्विको मतः। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। न द्वेष्टि द्वेष्टि अकुशलं कर्म कुशलेन अनुसज्जते, त्यागी सत्त्व समाविष्टो मेधावी छिन्न संशयः। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः, यस्तु कर्म फलत्यागी स त्यागीति अभिधीयते। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति अत्यागिनां प्रेत्य, न तु सन्न्यासिनां क्वचित्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। पञ्चेमानि महाबाहो कारणानि निबोध मे, साङ्ख्ये एकान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं, विविधाश्च पृथक् चेष्टा दैवं चात्र पञ्चमम्। ॐ तत्सत्। श्री कृष्ण परमात्मने स्वाहा। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः, न्याय्यं वा विपरीतं वा। पञ्चैते तस्य हेतवः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। तत्रैव श्रुतिकर्तरम् आत्मानं केवलं तु यः पश्यति अकृतबुद्धित्वात् न स पश्यति दुर्मतिः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यस्य बुद्धिर्यस्य न लिप्यते हत्वापि सैमर्लोकान् न हन्ति न निबध्यते। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। ध्यानं ध्येयं परिज्ञातं त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। ध्यानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्येने यथवत् शृणुतानि अपि। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्त्विकम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। पृथक्तेन पुनर्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यत्तु कृत्स्नवदेकस्मिन् कार्ये शक्तमहैतुकम् अतत्तर्थवदल्पञ्च तत्तामसं उदाहितम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। नियतं सङ्गरहितं परागवद्देशतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्त्विकम् उच्यते। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यत्तु कामेप्सुना कर्म षडहङ्कारेण वा पुनः क्रियते बहुलयशां तद्राजसम् उदाहितम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। अनुबन्धं क्षयं हिंसम् अनपेक्ष च पुरुषं मोहात् आरभ्यते कर्म यत्तत्तामसमुच्यते। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। मुक्तसङ्गो अनहंवादी धीति उत्साह समन्वितः सिद्धि असिद्धि निर्विकारः कर्ता सात्विक उच्यते। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। रागी कर्मफलप्रेक्षु लुब्धो हिंसात्मकया शुचि हर्ष शोकान्वितः कर्ता राजसः परिकीर्तितः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। अयुक्त प्राकृतः स्तब्धः शठो नैष्कृतिको अलसः विषादी दीर्घसिद्धि च कर्ता तामस उच्यते। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। बुद्धिर्भेदं धितश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्तेन धनञ्जय। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिशा पार्थ सात्त्विकी। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यया धर्ममधर्मं च कार्यं च अकार्यं च मेव च अयथावत् प्रजानाति बुद्धिः पार्थ राजसी। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। अधर्मं धर्ममिति या मन्यते तमसावृता सर्वर्थान् विपरीतांश्च बुद्धिः पार्थ तामसी। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। विद्या यया धायते मनः प्राणेन्द्रियक्रियः योगेन अभ्यभिचारिण्य विधिक्षा पार्थ सात्विकी। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यया तु धर्मकामार्थं धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी जितिक्षा पार्थ राजसी। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा। जिगीषा पठ्ठो कामुषि। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। सुखं तु इदानीं त्रिविधं शृणु मे भरतर्षभ। अभ्यासात् रमते यत्र दुःखं तन्त्र निगच्छति। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। यत्तदग्रे विषमिव परिणामे अमृतयूपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। विषयेन्द्रिय संयोगात् यत्तदग्रे अमृत उपमं परिणामे विषमिव तत्सुखं राजसं स्मृतम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। यदग्रे च अनुबन्धे च सुखं मोहनमात्मनः निद्रालक्ष्य प्रमादत्वं तत्तामसम् उदाहृतम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रभृतिर्मुक्तं योगिभिः शक्तिभिर्गुणैः। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। ब्राह्मणो क्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभावैर्गुणैः। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। शमो दमो तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चापि अपलायनं दानमीश्वरभावश्च क्षात्रं धर्म स्वभावजम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। कृषि गोरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। शेष्य कर्मणि अविरतः संसिद्धिं लभते नरः सकर्म निरतः सिद्धिं यथा विन्दति तच्छृणु। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं सकर्मणा कर्मभ्रश्च सिद्धिं विन्दति मानवः। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। श्रेयान् स्वधर्म विगुणः परधर्मात् स्वनुष्ठितात् स्वभावोऽन्यतं कर्म कुर्वन्नाप्नोति किल्बिषम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। असक्त बुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्यासेन अधिगच्छति। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं च सप्तादीन् विषयांस्त्यक्त्वा रागद्वेषौ च। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। विविक्त सेवी लघुवासी यद् वाक् काय मानसः ध्यान योग परमित्रं वैराग्यं उपाश्रितः। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्बुद्धिं लभते पराम्। ओम तत्सत् श्री कृष्ण परमात्मने स्वाहा। माम् अभिजानाति। यवन्यस्य स्मितत्वतः तत् मां तत्त्वत ज्ञात्वा विशते तदनन्तरम्। ॐ तत्सत् श्री विष्णु परमात्मने स्वाहा। सर्वकर्माणि अपि सदा कुर्वाण मद्व्यपाश्रयः मत्कुशलात् अवाप्नोति शाश्वतं पदमव्ययम्। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। चेतसा सर्वकर्माणि मयि सन्नस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्त सततं भव। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् करिष्यसि अथ चेत् त्वम् अहङ्कारं न श्रोष्यसि विनंक्ष्यसि। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। यद् अहङ्कारमाश्रित्य न यत्सैति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वं विनक्ष्यति। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। स्वभावजेन कौन्तेय निबद्ध तेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यसि अवशोऽपि तत्। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। ईश्वरो सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यच्चन्द्रमुखानि मायया। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। इति ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विनिश्चितम् अशेषेण यथेच्छसि तथा कुरु। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टो हि मे देहमिति तद् वक्ष्यामि ते हितम्। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे श्रोषि सत्यं प्रतिजाने प्रियोऽसि मे। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। इदं ते न तपुष्णाय न भक्ताय कदाचन न च अशुश्रूषावच्चं न च मां योऽभिसूयति। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। य इमं परमं गुह्यं मद्भक्तेषु विधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यति असंशयः। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। न च प्रश्नान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। अध्यक्षते च य इमं धर्मं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्याम् इति मे मतिः। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। श्रद्धावान् अनसूयश्च चेन्मादपि यो नरः सोऽपि मुक्तः शुभान् प्राप्नुयात् पुण्यकर्मणाम्। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। क्वचिदेतत् श्रुतं पार्थ त्वयैकाग्र्येण चेतसा कश्चित् अज्ञानसम्मोहः प्रणष्टं ते धनञ्जय। ॐ तत्सत् श्री कृष्ण परमात्मने स्वाहा। अर्जुन। अर्जुन उवाच। नष्टमोह स्थितिर्लब्धा तत्प्रसादान्मया अच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। सञ्जय उवाच। इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परम् एवं योगेश्वरात् कृष्णात् साक्षात् स्वयम्। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। राजन् संस्मृत्य संवादम् इममद्भुतम् केशवार्जुन पुण्यं हृष्यामि च मुहुर्मुहुः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। तच्च संस्मृत्य रूपमेत्यद्भुतं हरे विस्मयो मे महान् हृष्यामि च पुनः पुनः। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भुवि भुवानि। ॐ ब्रह्मर्पणं ब्रह्म होति ब्रह्म ब्रह्मयाहुः ब्रह्म एव गणगन्तव्यं ब्रह्म कर्म समाधिना। ॐ तत्सत् श्रीकृष्ण परमात्मने स्वाहा। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन দাদা প্লিজ আপনারা সংঘর্ষযোগো নাম অষ্টাদশোऽধ্যায়। জয় জয় রাধা কৃষ্ণ প্রেমানন্দে। শুধু ভক্তমণ্ডলী, আমাদের আলোচনা শেষ হয়নি। আপনারা কেউ দাঁড়াবেন না। যেখানে আছেন বসে পড়েন। অঞ্জলিটা আমরা একটু করে দিচ্ছি। যদি ভক্তমণ্ডলী, আমাদের অতিথিদেরকে বরণ করে সবাই মিলে আমরা একসাথে অঞ্জলি দিব। ॐ नमो भगवते वासुदेवाय। श्री श्री गीता भगवान् श्रीकृष्ण उवाच। गीता मे गयं पार्थ गीता मे सारमोत्तमं गीता मे ज्ञानमत्युग्रं गीता भुक्तिं गीता।